अथ श्री गोपाल स्तोत्रम्। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेषम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयम्। कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेषम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम्। आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेषम्। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामम्। लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेषम्। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डम्। हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेषम्। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेषम्। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः। गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेषं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं। दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं। वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेषम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयम्। नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेषम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयम्। कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेषम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम्। आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसी कुसुमकान्तिमुसं कुमारम्। सौन्दर्यसेवधिमुदारगुणाभिरामम्। लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रम्। पीताम्बरं मकरकुण्डलदीप्तगण्डम्। हाराभिराममभिरामकराङ्गुलीयम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षम्। कस्तूरिकातिलकशोभितफालभागम्। पूर्णेन्दुबिम्बवदनं मधुरावलोकम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः। नीलं नीलं नीलमालोकयामः। गोपं गोपं गोपमेवाश्रयामः। बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री। गण्डस्थलाधरसुधां सदयावलोकम्। दत्ताभयं च भुजदण्डयुगं विलोक्य। वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे। कल्याणकल्पलतिकां कमलां वहन्तम्। वक्त्रे दधानमतिसुन्दरमन्दहासम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयम्। गोपालबालवनिताभवने निधेयम्। नन्दाङ्गनानयनपङ्कजभागधेयम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशम्। कान्तासहस्रकुचमण्डलमण्डनीयम्। कामं विशालनयनं करुणैकसिन्धुम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम्। आलोलनेत्रमसितोत्पलकर्णपूरम्। आरूढपक्षिपतिमाश्रितकालमेघम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसी कुसुमकान्तिमुसं कुमारम्। सौन्दर्यसेवधिमुदारगुणाभिरामम्। लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रम्। पीताम्बरं मकरकुण्डलदीप्तगण्डम्। हाराभिराममभिरामकराङ्गुलीयम्। सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागम्। पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः। गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं। दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं। वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयम्। नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयम्। कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम्। आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामम्। लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डम्। हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागम्। पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः। गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयम्। नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयम्। कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम्। आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामम्। लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डम्। हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागम्। पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः। गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकम्। दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तम्। वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयम्। नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयम्। कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसीकुसुमकान्तिमुसं कुमारम् सौन्दर्यसेवधिमुदारगुणाभिरामम् लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षम् सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रम् पीताम्बरं मकरकुण्डलदीप्तगण्डम् हाराभिराममभिरामकराङ्गुलीयम् सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षम् कस्तूरिकातिलकशोभितफालभागम् पूर्णेन्दुबिम्बवदनं मधुरावलोकम् सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयम् नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभम् आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघम् सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामम् लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशं कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशं। बालं बालं बालमेव स्मरामः नीलं नीलं नीलमालोकयामः गोपं गोपं गोपमेवाश्रयामः बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृत मुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशं। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयं नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशं। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशं। आजानुदीर्घभुजमञ्चितकञ्चनाभं आलोलनेत्रमसितोत्पलकर्णपूरम् आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशं। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामं लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशं। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डं हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशं। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशं। बालं बालं बालमेव स्मरामः। नीलं नीलं नीलमालोकयामः। गोपं गोपं गोपमेवाश्रयामः। बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं। दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः। वक्षस्थले मणिमयाभरणाभिरामे कल्याणकल्पलतिकां कमलां वहन्तं। वक्त्रे दधानमतिसुन्दरमन्दहासं सञ्चिन्तयामि नृपगोपकुमारवेशम्। वेदान्तमस्तकगिरां प्रथमाभिधेयं गोपालबालवनिताभवने निधेयं। नन्दाङ्गनानयनपङ्कजभागधेयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। काञ्चीकलापकमनीयकटिप्रदेशं कान्तासहस्रकुचमण्डलमण्डनीयं। कामं विशालनयनं करुणैकसिन्धुं सञ्चिन्तयामि नृपगोपकुमारवेशम्। आजानुदीर्घभुजमञ्चितकञ्चनाभं आलोलनेत्रमसितोत्पलकर्णपूरम्। आरूढपक्षिपतिमाश्रितकालमेघं सञ्चिन्तयामि नृपगोपकुमारवेशम्। फुल्लातसीकुसुमकान्तिमुसं कुमारं सौन्दर्यसेवधिमुदारगुणाभिरामम्। लक्ष्म्यालयं कलितकौस्तुभमम्बुजाक्षं सञ्चिन्तयामि नृपगोपकुमारवेशम्। हस्तारविन्दयुगलीधृतशङ्खचक्रं पीताम्बरं मकरकुण्डलदीप्तगण्डं। हाराभिराममभिरामकराङ्गुलीयं सञ्चिन्तयामि नृपगोपकुमारवेशम्। कन्दर्पकान्तिमरुणाधरमायताक्षं कस्तूरिकातिलकशोभितफालभागं। पूर्णेन्दुबिम्बवदनं मधुरावलोकं सञ्चिन्तयामि नृपगोपकुमारवेशम्। बालं बालं बालमेव स्मरामः। नीलं नीलं नीलमालोकयामः। गोपं गोपं गोपमेवाश्रयामः। बालं नीलं गोपवेशं भजामः। वीक्षानीलालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधां सदयावलोकं। दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियो विहरणं च भवाम दासः।